अपवित्र पवित्रो वा सर्वावस्थां गतोऽपि वा यः स्मरेत् पुनरीकाक्षं स बाह्याभ्यन्तरशुचिः आवाहनं नारायणं पद्मभवं वशिष्ठं शक्तिं च तत्पुत्रपराशरं च व्यासं शुकं गौडपदं महान्तं गोविन्दयोगीन्द्रमथास्य शिष्यं श्रीशङ्कराचार्यमथास्य पद्मपादं च हस्तामलकं च शिष्यं तं त्रोतकं वार्तिककारमन्यान् अस्मद्गुरून् सन्ततमानतोऽस्मि The principle of transcendental meditation is simple. Being is bliss in its nature. A life in unity consciousness is a life of harmony. Harmony. Realization of the self is a prerequisite to proper evaluation of creation. He is able to do less and accomplish more. He is able to do nothing and accomplish everything.